वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशाला पक्षतः सर्वेषां कृते स्वागतं सुस्वागतं च व्याहरामि। मम नाम भवति प्रोफेसर किशोरचंद्र पाढ़ी। अद्य लघुशब्देन्दुशेखरग्रन्थस्य कारकप्रकरणम् आश्रित्य व्याख्यानं क्रियते। पत्रसंख्या भवति 13। पाठ्यांश नाम भवति प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रम्। अत्र मुख्याः अंशाः भवन्ति नागेशमते प्रातिपदिकार्थ सूत्रस्य विचारः एवं च सूत्रे मात्रग्रहणस्य प्रयोजनम्। प्रथमा विभक्ति विधानाय प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रं पाणिनिना प्रणीतम्। प्रातिपदिकार्थ मात्रे प्रथमा लिंगमात्राधिक्ये परिमाणमात्रे संख्यामात्रे च प्रथमा स्यात् इति सूत्रार्थः सम्पन्नः। अस्य सूत्रस्य अर्थविषये पूर्वस्मिन् पाठे मया विचारो विहितः। भट्टोजीदीक्षितमते प्रातिपदिकार्थस्वरूपम् अपि प्रतिपादितं। पंचकं प्रातिपदिकार्थ इति पक्षं समाश्रित्य सूत्रार्थः दीक्षितेन प्रदर्शितः। न्यूतोपस्थितिकः प्रातिपदिकार्थः इति नियमांशोऽपि तेन प्रदर्शितः। एवं क्रमेण दीक्षितस्य मते सूत्रे लिंगग्रहणं व्यर्थं। प्रातिपदिकार्थ इति सूत्रस्य स्थाने अर्थे प्रथमा इत्येव सूत्रं करणीयम् इति प्रौढमनोरमायां दीक्षितेन उक्तम्। अस्य आशयः भवति यत् सूत्रे लिंगग्रहणं नावश्यकं, परिमाणग्रहणम् अपि न कर्तव्यं, वचनग्रहणम् अपि न कर्तव्यं, मात्रग्रहणम् अपि नावश्यकं, केवलम् अर्थे प्रथमा इति सूत्रं करणीयम् इति दीक्षितस्य आशयः भवति। अर्थे प्रथमा इत्युक्ते कस्यार्थे प्रथमा भवति इति अस्माकं मनसि जिज्ञासा समुदेति। तदनन्तरम् उत्तरम् आयाति यस्मात् स्वादयः विधीयन्ते तस्यार्थे प्रथमा इति अर्थः लभ्यते। ज्ञाप्रातिपदिकात् इति सूत्रेण तत्र प्रातिपदिकात् इति अधिकारः आगच्छति। तेन लिङ्गविशिष्टप्रत्ययविशिष्टात् स्वादयः विधीयन्ते। अतएव केवलम् अर्थे प्रथमा इत्येव सूत्रं करणीयम् इति दीक्षितस्य आशयः भवति। परन्तु महाभाष्यकारादीनां वैयाकरणानां मते उचैः नीचैः इत्यत्रापि प्रथमाविधानार्थं सूत्रे प्रातिपदिकग्रहणं कृतं पाणिनिना। कुमारी वृक्षः कुण्डम् इत्यत्र प्रथमाविधानाय लिङ्गग्रहणं सार्थकं भवति। द्रोणः खार्याढकम् इत्यत्र प्रथमासिद्ध्यर्थं सूत्रे परिमाणग्रहणं कर्तव्यम्। एकः द्वौ बहवः इत्यत्र यद्यपि उक्तार्थानाम् अप्रयोगः इति न्यायेन पुनरपि प्रथमादयः न भवन्ति, तथापि उक्तेषु अपि एकत्वादिषु प्रथमाविधानाय वचनग्रहणम् आवश्यकम्। अधुना भट्टोजीदीक्षितस्य मते कः सूत्रस्य अर्थः इत्यस्मिन् विषये अस्माभिः विचारः कृतः। अद्य तु अस्मिन् पाठे विषयेऽस्मिन् नागेशस्य मतं विचार्यते। अर्थात् प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रस्य अर्थप्रतिपादनावसरे नागेशभट्टस्य जनमतं तन्मतम् एव अस्माभिः आलोच्यते। एवं च भट्टोजीदीक्षितनागेशयोः मध्ये मतभेदो दरीदृश्यते। अतएव नागेशभट्टस्य मतम् अधुना विचार्यते। नागेशस्य मते प्रातिपदिकार्थस्य किं स्वरूपम् अस्ति एतस्मिन् विषये अस्माभिः विचारः क्रियते। न्यूतोपस्थितिकः प्रातिपदिकार्थः इति यत् प्रातिपदिकार्थस्वरूपं दीक्षितेन प्रदत्तं तन्नागेशेन प्रत्याख्यातम्। नागेशस्य मते अत्रैव सूत्रे प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः। द्विकं प्रातिपदिकार्थ इति पक्षम् आश्रित्य एतत् नागेशेन उक्तम्। द्विकं नाम जातिः व्यक्तिश्च
प्रवृत्तौ निमित्तं जातिः जात्याश्रयः व्यक्तिः इति नागेशस्य मतम्। यस्य शब्दस्य शक्यार्थी यो अर्थः प्रकारतया भाषते स एव अर्थः प्रवृत्तिनिमित्तं। यथा घटे घटत्वं भवति प्रवृत्तिनिमित्तं घट इति प्रातिपदिके उच्चारिते कम्बुग्रीवादिमान् पदार्थविशेषः शक्यार्थः भवति। अत्र घटत्वं प्रकारतया अर्थात विशेषणतया भाष्यते, अतएव घटत्वं भवति प्रवृत्तिनिमित्तं। द्विकं प्रातिपदिकार्थ इति पक्षे नागेशः काशिकाकारस्य मतम् अपि उद्धरति। काशिकाकारः काशिकावृत्तौ प्रातिपदिकार्थसूत्रस्य प्रतिपादनावसरे उक्तं प्रातिपदिकार्थः सत्ता इति काशिकाकारः प्रतिपादयति। अत्र सत्ताग्रहणम् उपलक्षणं भवति। अत्राक्षेपात् व्यक्तेः ग्रहणं भवति। अतएव जातेः व्यक्तेश्च उभयोरपि ग्रहणं भवति प्रातिपदिकार्थपदेन। अर्थात द्विकं प्रातिपदिकार्थ इत्यपि काशिकाकारस्य मतं। जातेः व्यक्तिश्च यत्र अर्थान्तरं निरपेक्ष शब्दस्य प्रवृत्तिः स एव प्रातिपदिकार्थः इति न्यासकारस्यापि अभिमतं भवति। अत्र प्रश्नः आगच्छति, द्विकप्रातिपदिकार्थ इति पक्षे प्रातिपदिकार्थसूत्रोक्तं लिङ्गग्रहणं प्रमाणं भवति। यतोहि द्विकं प्रातिपदिकार्थः इति उक्ते जातेः व्यक्तेश्च ग्रहणं भवति, एवं च तत्र लिङ्गस्य प्रातिपदिकार्थशब्देन ग्रहणं न भवति। अतएव प्रातिपदिकार्थमात्रे प्रथमा इति नियमेन प्रथमा न सिद्ध्यति। अतएव लिङ्गग्रहणं सार्थकं भवति। यतो हि पंचकं प्रातिपदिकार्थ इति पक्षस्वीकारे लिङ्गग्रहणं व्यर्थं भवति। यतो हि प्रातिपदिकार्थपदेन तत्र जातिः व्यक्तिः लिङ्गं संख्या कारकं च ग्रहणं भवति। अतएव प्रातिपदिकार्थपदेन लिङ्गस्यापि ग्रहणात् सूत्रे पुनरपि लिङ्गग्रहणं व्यर्थं भवति। व्यर्थीभूय द्विकं प्रातिपदिकार्थः इति पक्षं ज्ञापयति। अत्र द्विविधः तदाश्रयः गृह्यते। यदा अस्माभिः उक्तं प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः इति नागेशेन प्रतिपादितं, तत्र तदाश्रयः कः इति जिज्ञासायाम् अत्र द्विविधः तदाश्रयः अस्माभिः स्वीकरिष्यते। मुख्यः तदाश्रयः आरोपित तदाश्रयश्च। आरोपितः नाम गौणः तदाश्रयः। यथा सिंह इति यदा अस्माभिः उच्चार्यते तत्र सिंहत्वम् एवं च तदाश्रयः सिंह इति द्वयोः बोधः भवति। सिंहत्वं तदाश्रयः सिंह इति अस्माभिः बुध्यते। परन्तु सिंहमाणवकः इत्यत्र माणवकः कदापि सिंहः भवितुं नार्हति। अतः अत्र माणवके सिंहत्वस्य आरोपः भवति। अयं भवति गौणतदाश्रयः। अस्य फलं भवति गोपीशब्दात् प्रातिपदिकार्थमात्रे प्रथमा विधानं। यदि आरोपित तदाश्रयः अस्माभिः न स्वीकरिष्यते तर्हि गोपीशब्दात् प्रथमा न सिद्ध्यति। यतो हि गोपशब्दात् गोपस्य स्त्री इति विग्रहे पुंजोगादाख्यायाम् इति सूत्रेण ङिस् प्रत्यये गोपीशब्दः निष्पन्नः भवति। अत्र गोपीशब्दे गोपजातित्वं नास्ति, केवलं गोपसम्बन्धात् गोपत्वम् आरोप्यते। अतः गोपः तदाश्रयः वर्तते। आरोपित तदाश्रय स्वीकारात् गोपीशब्दात् प्रातिपदिकार्थमात्रे प्रथमा विधीयते। अतएव आरोपित तदाश्रयः अस्माभिः स्वीकरिष्यते। प्रातिपदिकार्थमात्रे प्रथमा इत्यस्य किम् उदाहरणम् इति जिज्ञासायां नागेशेन समाहितं यत् अलिङ्गाः लिङ्गप्रवृत्तिनिमित्तकाश्च प्रातिपदिकार्थ इत्यस्य उदाहरणं। यथा अव्ययपुमादयः। अलिङ्गः इत्यस्य उदाहरणम् उचेः नीचेः। लिङ्गप्रवृत्तिनिमित्तकाः इत्यस्य उदाहरणं पुमान् स्त्री नपुंसकं। यतो हि अलिङ्गा यस्य शब्दस्य किमपि लिङ्गं नास्ति, त्रिषु लिङ्गेषु समानं भवति। यथा उचेः नीचेः।
एवं च लिङ्गप्रवृत्तिनिमित्तकाः इति शब्देन केवलं पुमान् स्त्री नपुंसकम् एतेषां त्रयाणाम् एव बोधः भवति। एतेषां लिङ्गम् एव प्रवृत्तिनिमित्तं भवति। यतोहि अत्र तद्भिन्नस्य लिङ्गस्य प्रयोगः न भवति। अन्ये सर्वे लिङ्गाधिक्ये इत्यस्य उदाहरणं द्विकं प्रातिपदिकार्थपक्षस्य आश्रयणे स्त्रीशब्दात् प्रथमा विभक्तिः न प्राप्नोति। यतोहि प्रातिपदिकार्थे वर्तमानात् प्रातिपदिकात् प्रथमा विधीयते। स्त्रीशब्दस्य प्रातिपदिकत्वं नास्ति इति शङ्का उदेति। अस्याः शङ्कायाः समाधानार्थं नागेशेन परिभाषा स्वीकृता। यतोहि प्रातिपदिकग्रहणेन लिङ्गविशिष्टस्यापि ग्रहणम् इति परिभाषा वर्तते। अनया परिभाषया लिङ्गविशिष्टस्य स्त्रीशब्दस्य प्रातिपदिकार्थत्वात् अत्रापि प्रातिपदिकार्थमात्रे प्रथमा इति प्रथमा सिद्ध्यन्ति। भवन्तः जानन्ति यत् प्रातिपदिकस्य किम् उदाहरणम् इत्यस्मिन् प्रसङ्गे भट्टोजीदीक्षितेन उक्तं यत् अलिङ्गानियतलिङ्गाश्च प्रातिपदिकार्थ इत्यस्य उदाहरणं। यथा अलिङ्गाः उच्चैः नीचैः एवं च नियतलिङ्गाः कृष्णः श्रीः ज्ञानम् इति। किन्तु अत्र नागेशमते कृष्णः श्रीः ज्ञानम् एतत् न प्रातिपदिकार्थ इत्यस्य उदाहरणम्, एतत्तु लिङ्गाधिक्य इत्यस्य उदाहरणं भवति। अयमेव विशेषः नागेशभट्टस्य मते। अत्र प्रश्नः समागच्छति यत् पञ्चकं प्रातिपदिकार्थः इति पक्षः नागेशः स्वीकरोति न वा? प्रातिपदिकार्थ इति सूत्रे द्विकं प्रातिपदिकार्थः पक्षः नागेशेन प्रतिपादितः। वस्तुतः पञ्चकं प्रातिपदिकार्थ इति पक्षः नागेशेन अङ्गीकृतः। मञ्जूषायाम् अपि अयं पक्षः सप्रमाणं ससूत्रं महता आडम्बरेण विचारितः। परन्तु अत्रैव सूत्रे अर्थात् प्रातिपदिकार्थ लिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे एव द्विकं प्रातिपदिकार्थः इति पक्षः स्वीकरणीयः इति नागेशस्य अभिमतम् आसीत्। एवं च अन्यत्र सर्वत्र पञ्चकं प्रातिपदिकार्थः इति तेनैव प्रतिपादितम्। अन्यथा सूत्रे लिङ्गग्रहणं व्यर्थं स्यात्। यदि द्विकं प्रातिपदिकार्थपक्षः अस्माभिः न स्वीकरिष्यते तर्हि प्रातिपदिकार्थसूत्रे लिङ्गग्रहणं व्यर्थं स्यात्। अतएव अत्रैव सूत्रे द्विकं प्रातिपदिकार्थः इति तेनैव प्रतिपादितं। सुमर्नपुंसकात् तस्माच्छसो नः पुंसि इत्यादि सूत्रं लिङ्गस्य प्रातिपदिकार्थत्वे प्रमाणम् अस्ति इति नागेशेन उक्तं। यतोहि पुंसि विद्यमानात् प्रातिपदिकात् शशो न स्यात् इति सूत्रार्थः भवति। पुंसि विद्यमानात् प्रातिपदिकात् अर्थात् पुल्लिङ्गे विद्यमानात् प्रातिपदिकात् इति अर्थस्वीकारेण तत्र लिङ्गम् अपि प्रातिपदिकार्थः इति स्वतः आगच्छति। लिङ्गस्यापि प्रातिपदिकार्थत्वादेव स्त्रियाम् इति सूत्रे भाष्ये स्त्रीत्वे द्वित्वे टाप् स्यात् इति सिद्धान्तितम्। अतएव पतञ्जलिना अपि उक्तं यत् लिङ्गं प्रातिपदिकार्थः। यदि लिङ्गं प्रातिपदिकार्थः न स्यात् तर्हि प्रत्ययस्य द्योतकत्वं कथं पतञ्जलिना स्वीकृतम्? अन्यथा स्त्रीत्वे वाच्ये टाप् स्यात् इत्यर्थः भाष्यकृता वक्तव्यः स्यात्। किन्तु एतत्तु पतञ्जलिना न उक्तं। पतञ्जलिना स्त्रियामिति सूत्रे भाष्ये स्पष्टतया प्रतिपादितम् उक्तं च यत् स्त्रीत्वे द्वित्वे एव टाप् स्यात्। अतएव प्रत्ययस्य द्योतकत्वं तैः साक्षात् अङ्गीकृतम्। अतएव लिङ्गं प्रातिपदिकार्थः इति नास्ति तत्र संशयः। एवं च कर्तृ कर्म कर्ण संप्रदान उपादान अधिकरणकारकाणां तिङ्गादि प्रत्ययद्वारा उक्तत्वे नाम अभिहितत्वे अभिहिते प्रथमा इति वार्तिकेन प्रथमा विभक्तिः विधीयते। परन्तु कारकं प्रातिपदिकार्थः इति पक्षे एतदसङ्गतं भवति। यतोहि तिङ्गादि प्रत्ययैः कारकाणां
उक्तता न संभवति। अभिहिते प्रथमा इति वार्तिकेन सिद्धं यत् कारकं प्रत्ययार्थः। यदि अभिहिते प्रथमा इति वार्तिकेन प्रथमा विभक्तेः विधानं भवति तर्हि तत्र कारकं भवति तिङ् प्रत्ययस्य अर्थः, न तु प्रातिपदिकार्थः। पंचकं प्रातिपदिकार्थ इति पक्षे कारकं भवति प्रकृतेः अर्थः अथवा प्रातिपदिकार्थः। इत्थं परस्पर विरुद्धार्थः समापतति इति प्रश्नः आयाति। अतएव पंचकं प्रातिपदिकार्थः इति पक्षे कारकं भवति प्रकृत्यर्थः एवं अभिहिते प्रथमा इति वार्तिकेन कारकं भवति प्रत्ययार्थः इति तत्र विरोधः समापतति। अत्रैव नागेशः समाधत्ते यत् अभिहिते प्रथमा इति वार्तिकस्य अयमेव अर्थः स्वीकरणीयः, अर्थात् तत्तत् प्रातिपदिकार्थगतकारकशक्तौ अन्येन विहितायां स्वार्थे प्रातिपदिकात् प्रथमा इति अर्थः यदि अस्माभिः स्वीकरिष्यते तर्हि न कोऽपि विरोधः भवति। यतोहि तत्र राम इति प्रातिपदिकार्थगतकारकशक्तौ अन्येन विहितायां स्वार्थे प्रातिपदिकात् प्रथमा इति अर्थः याति। अथवा रामः गच्छति इति वाक्ये रामः भवति कर्तृकारकः, अतएव राम इति प्रातिपदिकार्थगत कर्तृकारकशक्तौ अन्येन तिङ् प्रत्ययेन अभिहितायां मुक्तायां सत्यां स्वार्थः एव अवशिष्यते। अतएव स्वार्थे प्रातिपदिकात् प्रथमा इति अर्थकरणेन न कोऽपि दोषः एवं च परस्वयोः न कोऽपि विरोधः इति नागेशः समाधत्ते। अर्थात् कर्तृत्वादि प्रातिपदिकार्थः तिङ् प्रत्ययेन अभिहिते प्रथमा भवति इति वार्तिकार्थः स्वीकरणीयः। तेन कारकं मुख्यतया प्रातिपदिकस्य अर्थो भवति न तु प्रत्ययस्य। अतएव पंचकं प्रातिपदिकार्थ इति स्वीकारे जाति व्यक्ति लिंग संख्या कारकाणां बोधः भवति, किन्तु अत्र प्रातिपदिकार्थ सूत्रे केवलं द्विकं प्रातिपदिकार्थः एव स्वीकरणीयः, जातिः व्यक्तिश्च इति नागेशस्य सिद्धान्तः भवति। अधुना नागेशमते लिंगग्रहणस्य किं प्रयोजनमस्ति इत्यस्मिन् विषये अस्माभिः विचारः करिष्यते। भट्टोजीलिखितस्य मते तु लिंगग्रहणं व्यर्थं, परन्तु नागेशमते सूत्रे लिंगग्रहणं सार्थकं भवति। यतो हि अत्र सूत्रे प्रातिपदिकार्थशब्देन प्रवृत्तिनिमित्तं तदाश्रयश्च इति गृह्यते। तेन लिंगस्य प्रातिपदिकार्थत्वं न सिद्ध्यते। अतएव श्रीः कृष्णः ज्ञानं तटः तटितटम् इत्यादिभ्यः शब्देभ्यः प्रथमा विधानार्थं सूत्रे लिंगग्रहणम् आवश्यकम्। तटादिशब्दानामपि लिंगम् अर्थः। प्रथमा विभक्तिः लिंगस्य द्योतिका भवति। तटः इत्यत्र विसर्गस्य, तटम् इत्यत्र मकारस्य च तात्पर्यग्राहकत्वं रूपं द्योतकत्वं सर्वैः वैयाकरणैः स्वीकृतं। यतो हि नैयायिकानां मते तत्र मतभेदः वर्तते। नैयायिकानां मते लिंगं भवति प्रत्ययार्थः, किन्तु वैयाकरणानां मते लिंगं भवति प्रातिपदिकार्थः। एवं च नियतोपस्थितिकः प्रातिपदिकार्थः इति दीक्षितेन यः नियमांशः प्रदर्शितः तत्रार्थे किमपि प्रमाणं नास्ति। अतएव नियतोपस्थितिकः प्रातिपदिकार्थः इति नियमांशः न स्वीकरणीयः। लिंगाधिक्ये प्रथमा इत्यस्य उदाहरणं तु दीक्षितेन केवलं तटः तटी तटम् इति उक्तम्। अर्थात् यत्र अनियतलिंगाः भवन्ति तत्रैव लिंगाधिक्ये प्रथमा इति प्रथमा सिद्ध्यति इति दीक्षितस्य मतं भवति। किन्तु नागेशस्य मते तु लिंगस्य उदाहरणं भवति कृष्णः, श्रीः, ज्ञानं, तटः, तटी, तटम्। किमर्थम् इति चेत् तत्र प्रातिपदिकार्थपदेन
केवलम् अलिङ्गः लिङ्गप्रवृत्तिनिमित्तकः इत्यस्य एव ग्रहणं भवति। यत्र लिङ्गस्य आधिक्यम् अस्ति तत्र लिङ्गाधिक्ये प्रथमा भवति। लिङ्गाधिक्ये प्रथमा इत्यस्य उदाहरणं तु कृष्णः श्रीः ज्ञानं तटः तटि तटम् इत्येव उदाहरणं तैः उक्तं। यतो हि कृष्ण इति उक्ते केवलं पुंस्त्वस्य अधिकम् अस्ति, श्रीः इति उक्ते स्त्रीत्वस्य आधिक्यम् अस्ति, ज्ञान इति उक्ते तत्र नपुंसकस्य आधिक्यम् अस्ति। अतएव प्रातिपदिकार्थमात्रे प्रथमा इति प्रथमा न सिद्ध्यति। तदर्थं सूत्रे लिङ्गग्रहणं कृतं। तटः तटि तटम् इत्यत्र तु एकस्मिन् एव लिङ्गे तत्र तटशब्दस्य प्रयोगः न भवति। अमरकोशे लिखितम् अस्ति तटं त्रिषु, अतएव त्रिषु लिङ्गेषु तटशब्दस्य प्रयोगः भवति। अनियतलिङ्गत्वात् तत्र लिङ्गाधिक्ये प्रथमा सिद्ध्यति। एवं च तत्र प्रवृत्ते निमित्तं भवति, परन्तु विशेष्यं विशेषणम् इत्येव धर्मं प्रकारीकृत्य वृत्तिग्रहो भवति तस्यैव प्रवृत्तिनिमित्तत्वात्। तदनन्तरं नागेशमते परिमाणग्रहणस्य किं प्रयोजनम् इत्यस्मिन् विषये अस्माभिः विचारः करिष्यते। परिमाणत्वव्याप्य दृढत्वादि प्रवृत्तिनिमित्तं दृढत्वं तदाश्रयः परिमाणत्वेन परिमाणम् इत्यर्थः। अर्थात् परिमाणत्वावच्छिन्ने दृढत्वावच्छिन्ने च दृढशब्दस्य खण्डशः शक्ति तयोः अभेदश्च शब्दबोधे आकाङ्क्षाभाष्यः। परिमाणं च दृढादौ विशेषणं न तु विशेष्यम्। अतएव परिमाणत्वं न दृढपदप्रवृत्तिनिमित्तं किन्तु दृढत्वमेव। नागेशमते लिङ्गस्य यथा प्रातिपदिकार्थत्वं नास्ति तथैव परिमाणस्यापि प्रातिपदिकार्थत्वं नास्ति। सूत्रे मात्रग्रहणं कृतम्, अतएव प्रातिपदिकार्थमात्रे एव प्रथमा भवति। प्रातिपदिकार्थे एव प्रथमा भवति। यदि जाति एवं च व्यक्तिः तत् भिन्नः कश्चन तत्र न गृह्यते। यदि कस्यापि आधिक्यम् अस्ति तर्हि प्रातिपदिकार्थमात्रे प्रथमा इत्यनेन प्रथमा न सिद्ध्यति। अतएव कृष्णः श्रीः ज्ञानमित्यत्र यथा पुंस्त्वस्य स्त्रीत्वस्य नपुंसकस्य लिङ्गस्य आधिक्यम् अस्ति अतएव तत्र प्रातिपदिकार्थत्वं न सिद्ध्यति। तथैव दृढ इत्यत्र दृढत्वम् एवं दृढः इति बोधः भवति। जातेः व्यक्तेश्च बोधः भवति, किन्तु तदतिरिक्तस्य परिमाणस्यापि तत्र बोधः भवति। अतएव परिमाणस्यापि प्रातिपदिकार्थत्वं नास्ति, अतएव तत्र परिमाणग्रहणं कृतं। दृढः इत्यत्र परिमाणमपि अत्र अधिकं भाषते। अतः प्रातिपदिकार्थे प्रथमा इति प्रथमा न प्राप्नोति। दृढः इत्यत्र प्रथमा विधानाय प्रातिपदिकार्थापेक्षया परिमाणमपि अधिकं भासते चेत् ततोपि प्रथमा स्यात् इति अर्थेन प्रथमा विधानार्थं प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे परिमाणग्रहणं कृतं पाणिनिना इति लिखितस्य अभिमतं भवति। अर्थात् नागेशभट्टस्य मते दृढमपि दृढशब्दस्य अर्थः भवति। अत्र प्रश्नः समागच्छति, यदि दृढशब्दः इति उक्ते परिमाणस्यापि बोधः भवति तर्हि दृढः परिमाणम् इति सः प्रयोगः कथं स्यात् इति मनसि प्रश्नः आयाति। अस्य प्रश्नस्य समाधानाय नागेशः ब्रवीति यत् द्वौ ब्राह्मणौ इतिवत् स्पष्टार्थं दृढः परिमाणम् इति प्रयोगः भवति। अर्थात् ब्राह्मणौ इति उक्ते ब्राह्मणद्वयस्य बोधः भवति। यतो हि ब्राह्मण इति शब्दात् औ विभक्तौ ब्राह्मणौ इति रूपं भवति, औ इति द्वित्वस्य द्योतकः भवति। तदर्थं पुनरपि द्वौ शब्दप्रयोगस्य कापि आवश्यकता नास्ति। यतो हि ब्राह्मणौ इति उक्ते एव
ब्राह्मणद्वयस्य ज्ञानं भवति। अतएव द्वौ शब्दस्य कापि उपयोगिता नास्ति। किन्तु द्योतकाभ्यां वाचकाभ्यां द्विपद ब्राह्मणपदाभ्यां च एकस्य एव द्वित्वस्य प्रतीतिः भवति, न तु अन्यस्य। द्वि भवति वाचकः एवं ब्राह्मणः भवति वाचकः, औ भवति द्योतकः। अतएव द्वौ ब्राह्मणौ इत्युक्ते यथा ब्राह्मणद्वयस्य बोधः भवति, ब्राह्मणौ इत्युक्तेपि ब्राह्मणद्वयस्य एव बोधः भवति। तत्र द्वौ इति पदग्रहणस्य कापि आवश्यकता नास्ति। तथैव द्रोणः परिमाणम् इत्यत्रापि द्वाभ्यामपि एकमेव परिमाणं प्रतीयते। अतएव स्पष्टार्थम् एव तत्र द्रोणः परिमाणम् इति प्रयोगः भवति। अथवा अनेकार्थत्वात् इति नागेशेन उक्तम्। अथवा द्रोणशब्दस्य बहवः अर्थाः सन्ति। यथा द्रोणः काकः, अश्वस्थाम्नः पितुः द्रोणः, परिमाणविशेषः द्रोणः। यथा एकः श्लोकः वर्तते, केशवं पतितं दृष्ट्वा द्रोणहर्षम् उपागतः, रुदन्ते कौरवाः सर्वे हा हा केशव केशव। अत्र श्लोके द्रोणशब्दः प्रयुक्तः। द्रोणशब्दस्य अर्थः भवति अत्र काकविशेषः। अतएव केशवं पतितं दृष्ट्वा द्रोणः हर्षम् उपागतः नाम काकः हर्षम् उपागतः। एवं च अश्वस्थाम्नः पितुः नामोऽपि द्रोणः, यथा अर्जुनस्य गुरुः भवति द्रोणः। अतएव अत्र कस्य ग्रहणम् इति शङ्का भवति। अश्वस्थाम्नः पितुः ग्रहणस्य वा बोधः भवति, अथवा काकस्य बोधः भवति, अथवा परिमाणस्य बोधः भवति। अतएव अत्र अश्वस्थाम्नः पितुः काकस्य च बोधवारणाय एतादृशः प्रयोगः अर्थात् द्रोणः परिमाणम् इति प्रयोगः भवति। अर्थात् द्रोणपदस्य परिमाणम् अर्थः इति बोधनाय द्रोणः परिमाणम् इति प्रयोगः दृश्यते। अतएव तत्र द्रोणः परिमाणम् इति प्रयोगस्य साधुत्वम् अस्त्येव इति नागेशस्य अभिप्रायः भवति। अधुना परिमाणग्रहणविषये दीक्षितेन किम् उक्तम् एतद्विषये पूर्वपाठे अस्माभिः आलोचितं। किन्तु दीक्षितस्य मतं नागेशेन प्रत्याख्यातं। दीक्षितस्य मते सूत्रे परिमाणग्रहणं न कर्तव्यम्। एवं च द्रोणोऽभ्री इत्यत्र परिच्छेद्य परिच्छेदकभावेन व्रीहौ अन्वयार्थं सूत्रे परिमाणग्रहणं कृतं पाणिनिना इति प्रतिपादितम्। अर्थात् भेदसम्बन्धः तैः अङ्गीकृतः। अभेदसम्बन्धस्य स्वीकारः दीक्षितेन नैव कृतः। एतत् मतं नागेशेन प्रत्याख्यातं। नागेशः कथयति, यदि भेदसम्बन्धः अस्माभिः स्वीकरिष्यते तर्हि द्रोणोऽभ्रीः इति अनिष्टप्रयोगः प्रसज्येत। द्रोणः व्रीहिम् आनय इति अनिष्टस्य प्रयोगस्य साधुत्वम् अपि स्यात्। यतो हि अभेदान्वयस्थले एव समानविभक्तिगता व्युत्पत्तिः अस्माभिः स्वीकरिष्यते। यथा राज्ञः पुरुषम् आनय इत्यत्र भेदान्वयस्थले विशेषसमानविभक्तिकत्वं नास्ति। तथैव द्रोणः व्रीहिम् इत्यत्रापि समानविभक्तिकत्व अभावेपि तस्य साधुत्वं स्यात्। परन्तु एतादृशः प्रयोगः अस्माकम् इष्टः न भवति। द्रोणः व्रीहिम् आनय इति उक्ते आनय इति क्रियायाः कर्म भवति व्रीहि इति, किन्तु द्रोणो नास्ति। यदि अत्र अभेदान्वयः स्यात् तर्हि विशेषणवाचकपदस्य का विभक्तिः इति जिज्ञासायां तत्र विशेष्यवाचकपदे या विभक्तिः विशेषणवाचकपदे सा एव विभक्तिः स्यात् अभेदान्वयस्थले। अतएव द्रोणं व्रीहिम् आनय इति तु साधुप्रयोगः। किन्तु यदि अत्र भेदान्वयः अस्माभिः स्वीकरिष्यते तर्हि आनय इति क्रियया साकं द्रोण इत्यस्य न कश्चन सम्बन्धः। अतएव
ब्रीहि इत्यत्र एव कर्मसंज्ञा भवति एवं तत्र द्वितीया विभक्तिः, द्रोण इत्यत्र प्रथमा स्यात्। अतएव अयम् अनिष्टः प्रयोगः भवति। अनिष्टस्य प्रयोगस्य वारणाय तत्र भेदान्वयः नैव स्वीकर्तव्यः इति नागेशस्य मतम्। एवञ्च तिङ् समानाधिकरणे प्रथमा इति वार्तिक एकवाक्यतया भेदान्वये दृढोब्रीहि इति प्रयोगस्य असाधुत्वं स्यात्, यतोहि तत्र प्रथमा न सिद्ध्यति। परिमाणे प्रथमायां तिङ् समानाधिकरणे प्रथमा इति वार्तिकस्य विरोधः भवति। द्रोणपरिमाणस्य तिङ्गर्थवाचकत्वं नास्ति, यतोहि तिङ्गर्थस्य वाचक ब्रीहिरेव न तु द्रोणपरिमाणं। द्रोण इत्यनेन साकं क्रियायाः समानाधिकरणं नास्ति। द्रोणपरिमाणस्य तिङ्गर्थवाचकत्वाभावात् तिङ् समानाधिकरणे प्रथमा इति वार्तिकेन प्रथमा न सिद्ध्यति। अतएव दीक्षितस्य मतं न युक्तं भवति। एवं परिमाणग्रहण विषये कयटेनापि यदुक्तं तदपि नागेशेन प्रत्याख्यातम्। कयटेन उक्तं यत् अत्र सूत्रे परिमाणपदं भवते कर्मल्युडन्तम्, अर्थात् परि उपसर्गात् म्यङ् धातुः कर्मणि अर्थे लुट् प्रत्यय भवति। अर्थात् परिमीयते यत् तत् परिमाणम् इति अनया व्युत्पत्त्या परिमाणं पदं निष्पन्नम्। यदि परिमीयते यत् तत् परिमाणम् इति व्युत्पत्तिः अस्माभिः क्रियेत तर्हि परिमाणपदं प्रमेयपरं भवति। तत्र परिमेयः व्रीहि धान्य यवादिरूपेण अनेकविधः। इत्थं परिमेयबोधकस्य द्रोणादिशब्दस्य अनेकविधत्वेन न्यूतोपस्थितिकत्वं नास्ति, किन्तु अस्माभिः क्रियते तत्र द्रोणः भवति परिमाणं न तु परिमेयः। यदि कर्मव्युत्पत्तिः स्वीकरिष्यते तर्हि तत्र द्रोणादिशब्दः भवति परिमेयः। परिमेयस्य अनेकत्वात् द्रोणादिशब्दस्य न्यूतोपस्थितिकत्वं नास्ति। एवञ्च न्यूतोपस्थितिकः प्रातिपदिकार्थः इति नियमः तेन स्वीकृतः। तेन प्रातिपदिकार्थे प्रथमा इति सूत्रेण प्रथमा न सिद्ध्यति इति कयटस्य मतम्। आदौ शक्यार्थम् आदाय प्रथमा सिद्ध्यति सिंहशब्दात्, एवं माणवकशब्दात् अपि शक्यार्थम् आदाय प्रथमा सिद्ध्यति। यथा सिंहमाणवकः इत्यत्र अन्वयो भवति, तत्र अन्वय अनुपपत्ति पूर्विका लक्षणा अस्माभिः स्वीकरिष्यते। एवञ्च सिंहशब्दस्य सिंहसादृशार्थे लक्षणा भवति, अतएव दोषः नास्ति इति पक्षः यदि समीचीनः तर्हि सिंहमाणवक इत्यत्र यथा शक्यार्थमादाय अस्माभिः प्रथमा विहिता, तथैव द्रोणोब्रीहि इत्यत्रापि शक्यार्थमादाय द्रोणप्रातिपदिकात् प्रथमा अस्तु। तत्रापि द्रोणप्रातिपदिके न्यूतोपस्थितिकत्वम् अस्त्येव। अतएव आदौ शक्यार्थमादाय द्रोणरूपप्रातिपदिकात् प्रातिपदिकार्थमात्रे प्रथमा इति सूत्रेण प्रथमा भवतु। तदनन्तरं तत्र व्रीहि इत्यनेन साकम् अन्वयः भवति, अतएव न कश्चन दोषः। अतएव कयटस्य मतं समीचीनं न प्रतिभाति इति नागेशेन समाहितम्। एवञ्च न्यूतोपस्थितिकः प्रातिपदिकार्थः इति प्रातिपदिकार्थस्य यः अर्थः वा यत् स्वरूपं कयटेन प्रतिपादितं तदपि न समीचीनं, यतोहि नियमांशनिवेशे किमपि प्रमाणं नास्ति। प्रमाणाभावात् अयमेव पक्षः दोषयुक्तः। तदनन्तरं प्रातिपदिकार्थ लिंग परिमाण वचन मात्रे प्रथमा इति सूत्रे
प्रातिपदिकग्रहणस्य किं प्रयोजनं, लिङ्गग्रहणस्य किं प्रयोजनं, परिमाणग्रहणस्य किं प्रयोजनम्, एतद्विषये अस्माभिः आलोचितम्। अधुना तु वचनग्रहणस्य प्रयोजनविषये विचारः करिष्यते। भवन्तः जानन्ति, एकः द्वौ इत्यादि सिद्ध्यर्थम् अत्र सूत्रे वचनग्रहणं पाणिनिना कृतम्। एकशब्देन एकादिसंख्या उक्ता भवति, द्विशब्देन द्वित्वसंख्या उक्ता भवति, बहुशब्देन जसादिसंख्या उक्ता भवति। अतएव उक्तार्थानाम् अप्रयोगः इति न्यायेन एकादिशब्दात् विभक्तिः न प्राप्नोति। तेन उक्तार्थानाम् इति न्यायवादनार्थं सूत्रे वचनग्रहणं कृतं पाणिनिना। एकादयः शब्दाः एकत्वादिसंख्याविशिष्टसंख्येयवाचकाः भवन्ति। अतः प्रकारतया संख्यायाः उक्तत्वात् अर्थात विशेषणतया संख्यायाः उक्तत्वात् प्रथमा न प्राप्नोति। तत्र प्रथमा विधानाय सूत्रे वचनग्रहणं विहितम्। संख्यारूपार्थबोधक वचनग्रहण सामर्थ्यात् अत्र संख्यायाः उक्तत्वेपि प्रथमा भवति। प्रातिपदिकार्थसूत्रे अनविहिते इति अधिकारस्य उपस्थितिः भवति। यतोहि अनविहिते इति अधिकारे प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रं पठितम्। तेन अनविहिते प्रातिपदिकार्थे प्रथमा स्यात् इति अर्थः आयाति। किन्तु प्रातिपदिकार्थस्य अन्येन केनापि उक्तं न भवति। अतएव अनविहिते इति अधिकारस्य अत्र किमपि फलं नास्ति। फलाभावात् द्वयोः-द्विवचनैकवचने बहुषु बहुवचनम् इति संख्याविधायकशास्त्रेण अर्थात् संख्याविधायकसूत्रेण अनविहिते इत्यस्य एकवाक्यता भवति। तेन प्रातिपदिकार्थगतायाः एकत्वादिसंख्यायाः अनुक्ते प्रथमैकवचनं स्यात् इति अर्थस्य उपपत्तिः भवति। परन्तु एकप्रातिपदिकात् एकत्वस्य उक्तत्वात् प्रथमा न भवति, द्विप्रातिपदिकात् द्वित्वस्य उक्तत्वात् प्रथमा न प्राप्नोति, बहु इति प्रातिपदिकात् बहुत्वस्य उक्तत्वात् प्रथमा न प्राप्नोति। अतः प्रातिपदिकार्थसूत्रे वचनग्रहणम् इति नागेशस्य अभिमतम्। एवञ्च रामौ रामाः इत्यत्रापि संख्यायाः अधिकभाने अपि एकवाक्यता सामर्थ्यात् प्रथमा विभक्तेः विधानं भवति। एकवाक्यता नाम तत्र प्रातिपदिकार्थ इति सूत्रेण साकं द्वयोः-द्विवचनैकवचने एवं च बहुषु बहुवचनम् इत्यादीनां सूत्राणाम् एकवाक्यता भवति। अतएव एकवाक्यता सामर्थ्यात् रामौ रामाः इत्यत्रापि प्रथमा विभक्तेः विधानम् इति सिद्ध्यति। अत्र सूत्रे मात्रग्रहणस्य विचारः अधुना क्रियते। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति सूत्रे मात्रग्रहणं पाणिनिना कृतम्। अस्य मात्रग्रहणस्य किं प्रयोजनम् इत्यस्मिन् विषये महान् विचारः व्याख्याकारैः कृतः। तत्र नागेशेन विचारः प्रदर्शितः एवं च दीक्षितेनापि विचारः प्रदर्शितः। अनयोः मध्येपि मतभेदो दृश्यते। एतत् सर्वम् अधुना विचार्यते। प्रातिपदिकार्थलिङ्गपरिमाणवचनमात्रे प्रथमा इति अर्थविधायकं सूत्रं स्वादिसूत्रेण एकवाक्यतया प्रातिपदिकार्थादिषु प्रथमा विभक्तिः विधीयते। अतः प्रथमा विधायकम् इदं सूत्रम् इति एकः पक्षः, अर्थात् इदं विधिसूत्रम्। एवं च सु औ जस् अम् औ टु शस्
इति सूत्रं पाणिनिना प्रणीतं। तेन सूत्रेण सुऔजस् विभक्तीनां विधानं भवति। अतएव स्वादिसूत्रेण विहितानां सुऔजस् इत्यादीनां प्रत्ययानां नियामकम् इदं प्रातिपदिकार्थसूत्रम् इति अपरः पक्षः। अनेन नियमसूत्रम् इति आगच्छति। अतएव विधिसूत्रम् इति एकः पक्षः, नियमसूत्रम् इति अपरः पक्षः। प्रातिपदिकार्थसूत्रे मात्रग्रहणं सूत्रकारेण पाणिनिना विहितं। मात्रशब्दस्य अवधारणम् अर्थः। अवधारणं नाम अन्ययोगव्यवच्छेदः। योगः नाम सम्बन्धः, व्यवच्छेदो नाम अभावः, तथा च भेदवत् सम्बन्धस्य अभावः मात्रशब्दस्य अर्थः। यदि प्रातिपदिकार्थसूत्रं नियमसूत्रं भवति तत्रापि द्वौ पन्थानौ स्तः। तत्र नियमः द्विविधः भवति, प्रत्ययनियमः अर्थनियमश्च। प्रत्ययनियमपक्षे नियमः शरीरं भवति प्रातिपदिकार्थे एव प्रथमः। किमर्थमिति चेत् यतः एवकारः ततो अन्यत्र नियमः इति प्रवादः वर्तते। अतएव प्रातिपदिकार्थे एव शब्दस्य अन्वयः भवति, अन्यत्र नियमः तत्र प्रत्यये। अतएव प्रत्ययनियमपक्षे नियमशरीरं भवति प्रातिपदिकार्थे एव प्रथमः। अर्थनियमपक्षे नियमशरीरं भवति प्रातिपदिकार्थे प्रथमा एव। प्रातिपदिकार्थे एव प्रथमा इति प्रत्ययनियमपक्षे प्रातिपदिकार्थसूत्रे मात्रग्रहणं न कर्तव्यं। यतो हि नियमशरीरेण एव मात्रशब्दार्थः लभ्यते। यतो हि नियमशरीरं भवति प्रातिपदिकार्थ एव प्रथमा। यदि मात्रग्रहणं सूत्र क्रियेत तर्हि प्रातिपदिकार्थे एव प्रथमा इति सूत्रार्थः सम्पद्यते। अतएव सूत्रे मात्रग्रहणं व्यर्थं भवति। अर्थनियमपक्षेपि मात्रग्रहणं व्यर्थं। कर्मणि द्वितीया एव इति नियमेन कर्मत्वादि आधिक्येन प्रथमायाः व्यावृत्तिः सिद्ध्यति। यतो हि पंचकं प्रातिपदिकार्थ इति पक्षे तत्र राम इति प्रातिपदिके उच्चारिते सर्वेषां कारकाणां तत्र बोधः भवति। अतएव जत्र कर्मत्वादि आधिक्यम् अस्ति तत्र कर्मणि द्वितीया एव। यदि करणत्वस्य आधिक्यम् अस्ति तर्हि करणे तृतीया एव। यदि संप्रदानस्य आधिक्यम् अस्ति तर्हि संप्रदाने चतुर्थी एव। एवं क्रमेण नियमेन प्रथमायाः व्यावृत्तिः सिद्ध्यति। अतएव प्रातिपदिकार्थसूत्रे मात्रग्रहणं व्यर्थं भवति। अतः दीक्षितस्य मते मात्रग्रहणस्य किमपि प्रयोजनं नास्ति। मात्रग्रहणाभावेपि संबोधने च इति सूत्रज्ञापनेन कर्मादि आधिक्ये प्रथमायाः प्रवृत्तिः न भवति। यदि मात्रग्रहणाभावे संबोधने प्रथमा स्यात् तर्हि पाणिनिना संबोधने च इति सूत्रं किमर्थं प्रणीतं? यतो हि संबोधने च इति सूत्रं पाणिनिना प्रणीतं, तस्मात् अस्माभिः अनुमीयते यत् तत्र आधिक्ये प्रथमा न सिद्ध्यति। संबोधनस्य आधिक्यात् प्रथमा न सिद्ध्यति। अतएव संबोधने च इति सूत्रं निर्माय हे देवदत्त इत्यत्र प्रथमा विभक्तेः विधानं पाणिनिना कृतं। तथैव कर्मादि आधिक्ये अपि प्रथमा न भवति। अतएव मात्रग्रहणं नावश्यकम् इति दीक्षितेन प्रतिपादितम्। इतः पूर्वमपि आलोचनायाः प्रारम्भे मया उक्तं यत् अर्थे प्रथमा इत्येव सारम्, अर्थात् मात्रग्रहणं दीक्षितेन प्रत्याख्यातं। किन्तु
मात्रग्रहणविषये नागेशस्य किं मतम् अस्ति लघुशब्देन्दुशेखरे नागेशेन किमुक्तं तदेव अधुना आलोच्यते। नागेशभट्टस्य मते प्रत्ययनियमपक्षे मात्रग्रहणस्य प्रयोजनम् अस्ति, किन्तु अर्थनियमपक्षे मात्रग्रहणस्य आवश्यकता नास्ति। किन्तु अत्र सूत्रे प्रत्ययनियमपक्षः एव पाणिनेः अभिमतः आसीत्। प्रत्ययनियमपक्षे मात्रग्रहणस्य प्रयोजनम् अस्ति। सुऔजस् अमौडुसस् इत्यादिना सूत्रेण अम् औट् सस् इत्यादीनां प्रत्ययानां विधानं सम्भवति, परन्तु कर्मणि द्वितीया इति सूत्रं कर्मणि एव द्वितीया इति नियमयति। अर्थात् यत्र कर्मत्वरूपः अर्थः वर्तते तत्र द्वितीया विभक्तिः, अर्थान्तरं वर्तते न वा इति न तत्र विशेषः न तत्र आलोच्य विषयः अपि। प्रकृतनियमेन कर्मत्वसमानाधिकरणार्थान्तरस्य व्यावृत्तिः न भवति, अपितु कर्मत्व अभावसमानाधिकरणार्थान्तरे द्वितीया न भवति। अतः गां दोग्धि पयः इत्यत्र अपादानसंज्ञा कर्मसंज्ञयोः प्राप्तौ अपादानकारकम् उत्तराणि कारकाणि बाधन्ते उक्तरीत्या स्थितकर्मत्वम् आदाय द्वितीया भवति। यतो हि गां दोग्धि पयः इत्यत्र गोः पयोः दोग्धि इति वाक्यम् आसीत्। तत्र अकथितं च इति सूत्रेण गोः इत्यत्र कर्मसंज्ञा भवति। आदौ अपदानसंज्ञायाः प्राप्तिः एवं च अकथितं च इति सूत्रेण कर्मसंज्ञाः प्राप्तिः। यत्र उभयोः संज्ञयोः प्राप्तिः भवति तत्र विप्रतिषेधे परं कार्यम् इति नियमेन परसूत्रं भवति कर्मसंज्ञाविधायकं सूत्रम्। अतएव परत्वात् अपादानकारकं कर्मकारकं बाधते। अतएव स्थितकर्मत्वम् आदाय द्वितीया संभवति। सत्त्वे एव प्रथमा न तु तद् असत्त्वे इति नियमाकारः भवति प्रत्ययनियमपक्षे। अर्थात् प्रातिपदिकार्थ एव प्रथमा इति सिद्धान्तः। इत्थं यत्र प्रातिपदिकार्थत्वं नास्ति तत्र तत्र प्रथमा विभक्तिः अपि न सम्भवति। तेन अवद्यति पर्यागच्छति इत्यादौ अनर्थकनिपातेभ्यः प्रथमा विभक्तिः न सिद्ध्यति। यदि अनर्थकनिपातेभ्यः प्रथमा न स्यात् तर्हि सपूर्वायाः प्रथमा इत्यस्यापि प्रवृत्तिः न भवति। तेन घटः परो वै मम स्वं घटः पटो वै मे स्वम् इत्यादौ अस्मद् शब्दस्य मे आदेशः न भविष्यति। यतो हि वै इति अनर्थकनिपातस्य प्रथमा विभक्तेः अभावात् तन्निमित्तकः मे आदेशः न सम्भवति। सूत्रे मात्रग्रहणाकृते तु कर्मादियोग्यार्थक प्रातिपदिकात् चेत् तद्रहित स्वार्थे इत्यर्थस्वीकारात् न कोऽपि दोषः। अतएव प्रत्ययनियमपक्षः स्वीकरणीयः। एवं च प्रत्ययनियमपक्षं समाश्रित्य पाणिनिना प्रातिपदिकार्थसूत्रे मात्रग्रहणं कृतम् इति लिखितस्य अभिमतम्। परन्तु मात्रग्रहण विषये पतञ्जलेः इदमेव मतं भवति यत् अर्थनियमपक्षं स्वीकृत्य भाष्यकारेण मात्रग्रहणं प्रत्याख्यातम्। एवं च तहि उक्तं लाघवात् अर्थनियमपक्षम् अङ्गीकृत्य मात्रग्रहणं सूत्रे न कर्तव्यम्। अधुना अस्य विचारस्य कः संक्षेपः कः सारांशः इत्यस्मिन् विषये मया आलोच्यते। तत्र अस्य पाठ्यस्य सारांशः भवति नागेशमते द्विकं प्रातिपदिकार्थः
दीक्षितस्य मते पंचकम प्रातिपदिकार्थ। नागेश मते प्रवृत्तिनिमित्तं तदाश्रयश्च प्रातिपदिकार्थः। दीक्षितमते तु नियतोपस्थितिकः प्रातिपदिकार्थः। नागेश मते प्रातिपदिकार्थे प्रथमा इत्यस्य उदाहरणं भवति अलिङ्गाः लिङ्गप्रवृत्तिनिमित्तकाश्च यथा उचैः नीचैः पुमान् स्त्री नपुंसकम्। दीक्षितमते प्रातिपदिकार्थे प्रथमा इत्यस्य उदाहरणम् अलिङ्गाः नियतलिङ्गाश्च उचैः नीचैः कृष्णः श्रीः ज्ञानम्। नागेशमते लिङ्गाधिक्ये प्रथमा इत्यस्य उदाहरणं कृष्णः श्रीः ज्ञानं तटः तटी तटम्। दीक्षितमते लिङ्गाधिक्ये प्रथमा इत्यस्य उदाहरणं तटः तटी तटम्। नागेशमते द्रोणः इत्यत्र प्रथमासिद्ध्यर्थं सूत्रे परिमाणग्रहणम्। भट्टोजीदीक्षितस्य मते तु द्रोणः इत्यत्र परिच्छेद्य परिच्छेदक भाव संबंधेन अभेदान्वयर्थं सूत्रे परिमाणग्रहणम्। प्रत्यय नियम पक्षे सूत्रे मात्रग्रहणम् आवश्यकम् इति नागेशस्य मतम्। मात्रग्रहणस्य प्रयोजनं नास्ति इति दीक्षितस्य मतम्। प्रत्यय नियम पक्षः पाणिनिना अंगीकृतः। अर्थ नियम पक्षः पतंजलिना अंगीकृतः। लाघवात् अर्थ नियम पक्षं समाश्रित्य मात्रग्रहणं प्रत्याख्यातं पतंजलिना। अनेन प्रकारेण प्रातिपदिकार्थसूत्रस्य अर्थविचारः नागेशदिशा अस्माभिः विचारितः। एवं च प्रातिपदिकार्थसूत्रे मात्रग्रहणस्य किं प्रयोजनम् इत्यस्यापि विचारः विहितः। प्रसङ्गेऽस्मिन् नागेशस्य मतं, दीक्षितस्य मतं, महाभाष्यकारस्य मतं, पाणिनेः मतम् अपि मया उपस्थापितं। तत्र पाणिनेः प्रत्ययनियमपक्षः अभिमतः। इमं पक्षम् आश्रित्य सूत्रे मात्रग्रहणं कृतम् इति सिद्धान्तितम्। ओम शम।